राम हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीमनभगामिनी यस्यां हिरण्यं विन्दे जङ्गामस्वं पुरुषानः स्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनी सृजन् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् स्मितां हिरण्यप्रागारां ज्वलन्तीं तृप्तां तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिह पह्वये श्रियम् सम्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तव वृक्षाथ बिल्वः तस्य फलानि तपसा नुदन्तु माजान्तराजाश्च भाह्या अलक्ष्मीः वैतुमां देवसखः कीर्तिर्जमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे ज्येष्ठामलक्ष्मी नाशयाम्यः अभूतिमसमृद्धिं च सर्वान् निर्नुद मे गृहात् दुराधर्षां नित्यपुष्टां गरीषिणीम् ईश्वरेगं सर्वभूतानां त्वामिह पह्वये श्रियम् मनसकाममातुतिं वाचः सद्यमसीमहे वसूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्तमेन प्रजाभूतामयि सम्भव कर्तमा प्रियं वासय मे कुले मातरं पद्ममालिनीम् आवसृजन्तो स्निग्धानि जिक्लीतव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः कर्णीं यष्टिं पिङ्गळां पद्ममालिनीम् इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् ऊर्जां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीमनभगामिनी यस्यां हिरण्यं प्रभूतं गावोदास्यश्वान् विन्देजं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायता स्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व जातश्रिया निर्याय श्रियं वयोदरिद्रभ्यो ददातु श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः समिधामितद्युः
श्रिय एवैनं तच्छ्रियमादधाति सन्ततमृचा वषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षं महित्वा उपस्येते देव्यदिदेग्निमन्नादमन्ना ध्यायादधे आयङ्गोः प्रश्निरक्रमेदसनन् मातरं पुनः इतरञ्जभ्रयन् सुवः श्रद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः तस्य प्राणादपानत्यन्तश्चरति रोचना यक्ष्यन्महिषः सुवः यत्वा क्रुद्धः परोपमन्युना यदवर्त्या सुकल्पमग्ने दत्तभुनस्त्वाद्दीपयामसि ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे दद्देवावसवश्च समाभरन् दिदि देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चस पितॄणाम् श्रोत्रम् जक्षर्मणः देवी हिरण्यगर्भिणी देवी प्रसूदरी सदने सत्यायने शीला द्रवती सावित्री हनो देवी मह्यगी महाधरणे महाव्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिनी सुरसरिदिहा युमते जलदयने सृजन्धराजा सत्यन्ध परिमेदिनी परिधत्तङ्गाया कृष्णमतीं महीं देवीं माधवीं माधवप्रिया लक्ष्मी प्रियसखीं देवीं अमाम्यच्युतवल्लभा धनर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् धनर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नोधरा प्रचोदयात् श्रोणामृतस्य पुण्यामस्य उपसृणोमि वाचम् महीं देवीं विष्णुपत्नीमजूर्या तदेति मे नागं हविषा यजामः रेधा विष्णुरुगायो विचक्रमे महेन् दिवं पृथिवीमन्तरिक्षम् तच्छ्रोणेति श्रव इच्छमाना अन्यग्श्लोकं यजमानाय गृह्णते कृणाहि भगवते सवितराधिपत्यै पयस्वतिरन्तिराशानो अस्तु ध्रुवदिशां विष्णु
विष्णुपत्न्यघोरास्येषाना सहसोया मनोता बृहस्पतिर्मातरिश्वोतवाजः सन्धवानावाता अभिनो गृह्णन्तु विष्टम्भो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी तन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्तेवाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि सतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः तन्नो मित्रस्य वरुणः तन्नो भवत्वर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश तमवादिशं सत्यमवादिश तन्मामवीति तद्वक्तारमावीत् आवीर्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाजेया ज्योतिदाय चारुदिता तस्यै वाचे नमो नमो वाजे नमो वाचस्पतये नमर्षिभ्यो मन्त्रकृभ्यो मन्त्रपदेभ्यो मामृषय मन्त्रकृतो मन्त्रपदय पराजुर्मामृषे मन्त्रकृतो मन्त्रपदे पराजम् वैश्वदेवी वाजमद्यासगं शिवामदस्तां जुष्टा देवेभ्यश्चर्म मे शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तृणमुपस्तरणं मे प्रजायै पशूना भूयादुपस्तरणमहं प्रजायै पशूना भूयासं प्राणमानौ मृत्युर्मापातं प्राणमानौ मामाश्रेष्ठं मधुमनेष्ये मधु
मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमते देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्या मनुष्येभ्यस्तं देवा अवन्तु शोभाये पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपदये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् सन्ना अस्तु द्विपदे चतुष्पदे शान्ति शान्ति शान्तिः तन्नो वातः पवताम् मातुरेश्वासन्नस्तवतु सूर्यः अहनिशं भवन्तु नश्चर्यं रात्रि मुषानोऽभ्यच्छतु समादित्य उदेतु नः चन्द्रमा भव सुमृळीका सरस्वती मादेव्यो मसन्दृशे इडायैवास्त्वशिवास्तु मद्वास्तुमन्तो भूयास्ममावास्तु स्मर्जवास्तस्य भूयात् योऽस्मान् वेष्ठियं च वयं द्विष्मः प्रतिष्ठा से प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाश्चेत्स्मह्य प्रतिष्ठा स्वभूयात् योऽस्मान् वेष्टियं च वयं द्विष्मः वातवाहि भेषजम् विवादवाहि यत्र हे विश्वभेषज देवानां दूत ईयसे विमो वातो वातासिन्धोरापरवतः क्षम्ये अन्य आवातु परा न्यावातु यद्रपः ततो वादते गृहे मृतस्य निधिर्हितः ततो न देहि जीवसे ततो न धेहि भेषज ततो नमः आवहवाद आवातु भेषजम् शम्भर्मयो भर्न हृदय प्रण आयोगं सितारिषद् इन्द्रस्य गृहासिदन्त्वा प्रपद्ये सहयन्मे अस्ति तेन प्रपद्ये भुव प्रपद्ये शुभ प्रपद्ये भूर्भुवस्सुव प्रपद्ये वायुं प्रपद्ये नार्ता देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापदे
ब्रह्मकोशम् ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरम् बृहदग्नयः पर्वताश्च जज वातस्वस्त्याम् स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानो मृत्युर्मपदम् प्राणपानो मामाहासिष्ठन् मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयेन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु भिरक्तभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः मित्रवरुणमहन्तमदितिश्चिन्धु पृथिवी उदद्योः प्रयानश्चित्रा भुवदूते सदा वृधः सखा प्रयासतिष्ठया वृता तस्त्वा सत्यो मदानाम् मगं हिष्ठो मत्सदन्धसः दृढाचिन्तारुजेवसु अभीषु नः सखीनाममिता चरितॄणाम् भवस्योतिभिः सुपर्णा उपसेदुरिन्द्रं प्रियमेधार्षज नाथमानाः विद्वान्तमो हि पूर्तिरक्षर्मध्यस्मान् निधयेव बद्धान् सन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिश्रवन्तु नः ईशानावार्याणाम् क्षयन्तिश्चर्षणीनाम् भूयाजामि भेषज सुमित्र न आप ओषधयः सन्तु तन्मित्रास्तस्मै भूया सूर्योऽस्मान् द्वेष्टियं च वयं विष्मः तिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः स्मा अरङ्गमामभूयस्य क्षयाय जिन्वथ आपो जनयथा जनः शान्तासाग्निना शान्तासामे शान्तासुचगुं शमयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजगं शमयतु शान्तसादित्येन शान्तसामे शान्त सुजगुं शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्जौ शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः
शान्तिर्वनस्पतयः शान्तिर्गो शान्तिरजा शान्तिरश्व शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्रह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः शान्त्या सर्वशान्त्या मह्यं निबधे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः आयुषा स्वायुषो दोषधीनागुण्डसेनात् पर्जन्यस्य शुष्मेणोदस्थामृतागम् चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् अस्येम शरदशतं जीवेम शरदशतं दाम शरदशतं मोदाम शरदशतं भवाम शरदशतं शृणवाम शरदशतं प्रब्रवाम शरदः शतमजेदास्याम शरदः शतञ्जसूर्यं दृशे उदगान् महतोर्नवात् विभ्राजमानः शरीरस्य मध्यात् समावृषभलोहिताक्षः सूर्यो विपश्चित् मनसा पुनातु ब्रह्मणश्चोदन्यसि ब्रह्मण आनेस्व ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण महेहादिदमेनेन महदन्तरिक्षं दिवन्दाधारपृथिवीगं सदेवान् यदहं वेदरदहं धारयाणि मामत्वैराधिविश्वसतो मेधामनीषे मा विशतागम् समीचे भूतस्य भव्यस्यावरुध्ये सर्वमायुरयानि सर्वमायुरयानि आभिर्गेर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्यामा ब्रह्मप्रवधिष्मदन्न माहासीते ॐ शान्ति शान्ति शान्तिः व्याख्यास्यामः वर्णस्वरः बलं समसन्तानः शिक्षाध्यायः सहनौ यशः
ब्रह्मवर्चसम् अथादस्सगं हिताय उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि प्रजमध्यात्मा महासंहिता इत्याचक्षते अथाधिलोक पृथिवी पूर्वरूप गौरुत्तररूप आकाशसन्धिः वायुसन्धान इत्यधिलोक अथाधिज्योतिष अग्निः पूर्वरूप आदित्य उत्तररूप आपसन्धिः वैद्युतसन्धान इत्यधिज्योतिष अथाधिविद्या आचार्यः पूर्वरूप देवास्युत्तररूप विद्यासन्धिः प्रवचनको सन्धान इत्यधिविद्यम् अथाधिप्रज पूर्वरूप कृतोत्तररूप प्रजासन्धिः प्रजननको सन्धान इत्यधिप्रज अथाध्यात्मा धराहनः पूर्वरूप उत्तराहनरुत्तररूप सन्धिः वासन्धान इत्यध्यात्मा इति महासंहिताः एवमेतमहासंहिता व्याख्याता वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन छन्दसामृषभो विश्वरूपः बभूव तमेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारण भूयासं शरीरं मे विचर्षणम् मे भ्यां भूरिविश्रुवा ब्रह्मणोऽसि मेधयाभिदः तं मे गोपाय वाणाचिरमात्मनः मम गावश्च अन्नपाने च सर्वदा मे श्रियमावह ओमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा यशो जने सा निस्वाहा जानवस्य सानि स्वाहा द्वाभग प्रविशानि स्वाहा प्रवेश स्वाहा तस्मिन् सहस्रशाखे भगाहं त्वयि मृजे
स्वाहा यथा प्रवताजन्ते धामासा आहर्जन एवं मां ब्रह्मचारिणः धारयन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्य स्वाहा भुवस्सुमरिदिवा एतास्तिस्व व्याहृदयः आसामुहस्मैतां चतुर्थी महाजनस्य प्रवेदयते मह एते ब्रह्मा आत्मा अङ्गान्यन्या देवता भूरिति वा अयं लोकः इत्यन्तरिक्षा वरेत्यसौ लोकः इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते देवा अग्निः भुव इति वायुः सुवरित्यादित्यः इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिषोषि महीयन्ते भूरिदिवार्जः वयति सामानि वरिति यजुगुंषि वयति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते देवै प्राणः भुव इत्यपानः दिव्यानः इत्यन्नम् अन्नेन वाव सर्वे प्राणमहीयन्ते तावायेताश्चतस्रश्चतुर्धा तदस्रश्चतस्र व्याहृदयः आयो वेदा वेद ब्रह्मा सर्वेस्मै देव बलिमाहरन्ते न्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः हिरण्मयः अन्तरेण तालुके एषस्तन इव फलम्बते इन्द्रयोनिः यद्रासौके शान्त विवर्धते ह्यशीर्षकपाले यज्ञो प्रतिष्ठते इति वायौ सुवरिद्यादित्ये आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाग्मतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः ततो भवति आकाशशरीरं ब्रह्मा सत्यात्म प्राणारामम् मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीन योग्योपा
क्षञ्जोर्दिशो वा तरदिशाः अग्निर्वायुरादिभ्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा अधाध्यात्मा प्राणायानमन उदानः समानः चक्षुश्रोत्रं मनोवाक्पके कर्ममायो सज्जस्नारास्थिमज्जा एतदधिविधाय ऋषिरवोचते पाण्डं वा इदयो सर्वं पाङ्क्तेनैव पाङ्क्तज्ञस्पृणोतीति ओमिति ब्रह्मा ओमिति दगं सर्वम् ओमित्येतदनुकृतिः स्मवा अभ्यश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ते आकाशामिति शस्त्राणि सजुंसन्ति ओमित्यध्वर्यो प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसूति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नः ब्रह्मोपप्नवनीति ब्रह्मैवोपाप्नोति रञ्जस्वाध्याय प्रवचने च अत्यञ्च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजाश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सद्यमिति सद्यवचाराधिदरः वैदितवो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने ये वेति नादो मोद्गल्यः तद्धितपस्तद्धितपः वृक्षस्य रेरिव कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्रो वाजिनेव स्वमृतमस्मि रविनगं सवर्चसम् सुमेधामृतोक्षितः इति त्रिसङ्गोर्वेदानुवचनम् वेदमनोच्याचार्यो देवासिन मनुषास्ति सत्यं वद धर्मञ्जन स्वाध्यायान् मा
ప్రమదః ఆచార్యాయ ప్రియం ధనమాహృత్య ప్రజాతంతుం మాయవ సత్యాన్న ప్రమదితవ్యం ధర్మాన్న ప్రమదితవ్యం కుశలాన్న ప్రమదితవ్యం ఓద్యేన ప్రమదితవ్యం స్వాధ్యాయ ప్రవచనాభ్యాం న ప్రమదితవ్యం ఏవమిదృకార్యాభ్యాం ప్రమదితవ్యం మాతృదేవో భవ పితృదేవో భవ ఆచార్యదేవో భవ అతిథిదేవో భవ నాన్యనవద్యాని కర్మాణి తాని సేవితవ్యాని ఇతరాని యాన్యస్మాకం సుచరితాని తాని త్వయోపాస్యాని ఇతరాణి ఏకేజాస్మచ్ఛ్రేయాగంసో బ్రాహ్మణాః తేషాం ప్రయాసనేన ప్రశ్వసితవ్యం శ్రద్ధయా దేయం అశ్రద్ధయా దేయం ప్రియా దేయం ప్రియా దేయం ధియా దేయం సంవిదా దేయం అదయది తే కర్మ విచికిత్సా వృత్త విచికిత్సా తద్ర బ్రాహ్మణ సంహర్షిణః యుక్తాః ధర్మకామాస్యుః యాతే తత్ర వర్తిరన్ వ్యాఖ్యాతేషు బ్రాహ్మణ సంహర్షిణః యుక్తాః ధర్మకామాస్యుః యాతే తేషు వర్తిరన్ తథాదేషు వర్తేథాః దేశః ఏష ఉపదేశः వేదోపనిషత్ ఏతదనుశాసనम् ఏవముపాసితవ్యం ఏవముచైతదుపాస్యామ్ గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలె కమ్మని మేన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా అద్దము చూచే వేలే అప్పటప్పటికిని అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికిని
అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలె కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు విట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలె కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా ఆ